अथ षोडशोऽध्यायः। श्रीशुक उवाच अथ देवऋषिराजन् सम्परेतं नृपात्मजं दर्शयित्वेति होवाच ज्ञातीनामनुशोचताम्। नारद उवाच जीवात्मन् पश्य भद्रं ते मातरं पितरं च ते सुहृदो बान्धवास्तप्ताः शुचा त्वत्कृतया भृशं कलेवरं स्वमाविश्य शेषमायुः सुहृद्वृतः भुङ्क्ष्व भोगान् पितृप्रत्तान् अधितिष्ठन् नृपासनं। जीव उवाच कस्मिन् जन्मन्यमीमह्यं पितरो मातरो भवन् कर्मभिर्भ्राम्यमाणस्य देवतिर्यं नृयोनिषु बन्धुज्ञात्यरिमध्यस्थ मित्रोदासीन विद्विषः सर्व एव हि सर्वेषां भवन्ति क्रमशो मिथः यथा वस्तूनि पण्यानि हेमादीनि ततस्ततः पर्यटन्ति नरेष्वेवं जीवो योनिषु कर्तृषु नित्यस्यार्थस्य सम्बन्धो ह्यनित्यो दृश्यते नृषु यावद्यस्य हि सम्बन्धो ममत्वं तावदेव हि एवं योनिगतो जीवः स नित्यो निरहङ्कृतः यावद्यत्रोपलभ्येत तावत् स्वत्वं हि तस्य तत् एष नित्यो व्ययः सूक्ष्म एष सर्वाश्रयः स्वदृक् आत्ममायागुणैर्विश्वम् आत्मानं सृजति प्रभुः न ह्यस्याति प्रियः कश्चिन्नाप्रियः स्वः परोऽपि वा एकः सर्वधियां द्रष्टा कर्तॄणां गुणदोषयोः नादत्त आत्मा हि गुणं न दोषं न क्रियाफलम् उदासीनवदासीनः परावरदृगीश्वरः। श्रीशुक उवाच इत्युदीर्य गतो जीवो ज्ञातयस्तस्य ते तदा विस्मिता मुमुचुः शोकं छित्त्वात्मस्नेहशृङ्खलां निर्हृत्य ज्ञातयो ज्ञातिर्देहं कृतोचिताः क्रियाः तत्यजुर्दुस्त्यजं स्नेहं शोकमोहभयार्तिदं बालघ्न्यो व्रीडितास्तत्र बालहत्या हतप्रभाः बालहत्याव्रतं चेरुर्ब्राह्मणैर्यन्निरूपितं यमुनायां महाराज स्मरन्त्यो द्विजभाषितं स इत्थं प्रतिबुद्धात्मा चित्रकेतुर्द्विजोक्तिभिः गृहान्धकूपान् निष्क्रान्तः सरः पङ्कादिवद्विपः कालिन्द्यां विधिवत् स्नात्वा कृतपुण्यजलक्रियः मौनेन संयतप्राणो ब्रह्मपुत्राववन्दत अथ तस्मै प्रपन्नाय भक्ताय प्रयतात्मने भगवान् नारदः प्रीतो विद्यामेतामुवाचः। ॐ नमस्तुभ्यं भगवते वासुदेवाय धीमहि प्रद्युम्नाय निरुद्धाय नमः संकर्षणाय च नमो विज्ञानमात्राय परमानन्दमूर्तये आत्मा रामाय शान्ताय निवृत्तद्वैतदृष्टये आत्मानन्दानुभूत्यैव न्यस्तशक्तिर्मये नमः। ऋषिकेशाय महते नमस्ते विश्वमूर्तये वचस्युपरते प्राप्य य एको मनसा सह अनामरूपश्चिन्मात्रः सोऽव्यान्नः सदसत्परः यस्मिन्निदं यतश्चेदं तिष्ठत्यप्येति जायते मृण्मयेष्विव मृज्जातिस्तस्मै ते ब्रह्मणे नमः। यन्न स्पृशन्ति न विदुर्मनोबुद्धीन्द्रियासवः अन्तर्बहिश्च विततं व्योमवत्तन्नतोऽस्म्यहं देहेन्द्रियप्राणमनोधियो मे यदंशविद्धाः प्रचरन्ति कर्मसु नैवान्यदा लोहमिवा प्रतप्तं स्थानेषु तद्द्रष्टृपदेशमेति। ॐ नमो भगवते महापुरुषाय महानुभावाय महाविभूतिपतये सकलसात्वतपरिवृढनिकरकरकमलकुड्मलोपलालितचरणारविन्दयुगल परम परमेष्ठिन्नमस्ते। श्रीशुक उवाच भक्तायैतां प्रपन्नाय विद्यामादिश्य नारदः यया वङ्गिरसा साकं धाम स्वायम्भुवं प्रभो चित्रकेतुस्तु विद्यां तां यथा नारदभाषितां धारयामास सप्ताहम् अभक्षः सुसमाहितः ततश्च सप्तरात्रान्ते विद्यया धार्यमाणया विद्याधराधिपत्यं स लेभे प्रतिहतं नृपः ततः कतिपयाहोभिर्विद्ययेद्धमनोगतिः जगाम देवदेवस्य शेषस्य चरणान्तिकं मृणालगौरं क्षितिवाससं स्फुरत्किरीटकेयूरकटित्रकङ्कणं प्रसन्नवक्त्रारुणलोचनं वृतं ददर्श सिद्धेश्वरमण्डलैः प्रभुं तद्दर्शनध्वस्तसमस्तकिल्बिषः स्वच्छामलान्तःकरणोऽभ्ययान्मुनिः प्रवृद्धभक्त्या प्रणयाश्रुलोचनः प्रहृष्टरोमानमदादिपूरुषं स उत्तमश्लोकपदाब्जविष्टरं प्रेमाश्रुलेशैरुपमेहयन्मुहुः प्रेमोपरुद्धाखिलवर्णनिर्गमो नैवाशकत्तं प्रसमीडितुं चिरं ततः समाधाय मनोमनीषया बभाष एतत्प्रतिलब्धवागसौ
नियम्य सर्वेन्द्रियबाह्यवर्तनं जगद्गुरुं सात्वतशास्त्रविग्रहं चित्रकेतुरुवाच अजितजितः सममतिभिः साधुभिर्भवान् जितात्मभिर्भवता विजितास्तेऽपि च भजतामकामात्मनां य आत्मदोति करुणः तव विभवः खलु भगवन् जगदुदयस्थितिलयादीनि विश्वसृजस्त्यांशांशास्तत्र मृषा स्पर्धन्ते पृथगभिमत्या परमाणुपरममहतोस्त्वमाद्यन्तान्तरवर्ती त्रयविधुरः आदावन्तेऽपि च सत्त्वानां यद्ध्रुवं तदेवान्तरालेऽपि क्षित्यादिभिरेष किलावृतः सप्तभिर्दशगुणोत्तरैराण्डकोशः यत्र पतत्यणुकल्पः सहाण्डकोटिकोटिभिस्तदनन्तः विषयतृषो नरपशवो य उपासते विभूतिर्न परं त्वां तेषामाशिष ईश तदनु विनश्यन्ति यथा राजकुलं कामधियस्त्वयि रचिता न परमरोहन्ति यथा करम्भबीजानि ज्ञानात्मन्यगुणमये गुणगणतोऽस्य द्वन्द्वजालानि जितमजित तदा भवता यदाह भागवतं धर्ममनवद्यं निष्किञ्चनाये मुनय आत्मा रामायमुपासते पवर्गाय विषममतिर्न यत्र नृणां त्वमहमिति मम तवेति च यदन्यत्र विषमधिया रचितो यः स ह्यविशुद्धः क्षयिष्णुरधर्मबहुलः कः क्षेमो निजपरयोः कियानर्थः स्वपरद्रुहाधर्मेण स्वद्रोहात्तव कोपः परसम्पीडया च तथा धर्मः न व्यभिचरति तवेक्षायया ह्यभिहितो भागवतो धर्मः स्थिरचरसत्त्वकदम्बेष्वपृथग् धियो यमुपासते त्वार्याः न हि भगवन्न घटितमिदं त्वद्दर्शनान् नृणामखिलपापक्षयः यन्नाम सकृच्छ्रवणात् पुल्कसकोऽपि विमुच्यते संसारात् अथ भगवन् वयमधुना त्वदवलोकपरिमृष्टाशयमलाः सुरऋषिणा यदुदितं तावकेन कथमन्यथा भवति विदितमनन्तसमस्तं तव जगदात्मनो जनैरिहाचरितं विज्ञाप्यं परमगुरोः कियदिव सवितुरिव खद्योतैः नमस्तुभ्यं भगवते सकलजगत्स्थितिलयोदयेशाय दुरवसितात्मगतये कुयोगिनां भिदा परमहंसाय यं वैश्वसन्तमनुविश्वसृजश्वसन्ति यं चेकितानमनुचित्तय उच्चकन्ति भूमण्डलं सर्षपायति यस्य मूर्ध्नि तस्मै नमो भगवतेस्तु सहस्रमूर्ध्ने। श्रीशुक उवाच संस्तुतो भगवानेव मनन्तस्तमभाषत विद्याधरपतिं प्रीतश्चित्रकेतुं कुरुद्वः। श्रीभगवानुवाच यन्नारदाङ्गिरोभ्यां ते व्याहृतं मेऽनुशासनं संसिद्धोऽसि तया राजन् विद्यया दर्शनाच्च मे अहं वै सर्वभूतानि भूतात्मा भूतभावनः शब्दब्रह्म परं ब्रह्म ममोभे शाश्वती तनु लोके विततमात्मानं लोकं चात्मनि सन्ततम् उभयं च मया व्याप्तं मयि चैवोभयं कृतं यथा सुषुप्तः पुरुषो विश्वं पश्यति चात्मनि आत्मानमेकदेशस्थं मन्यते स्वप्न उत्थितः एवं जागरणादीनि जीवस्थानानि चात्मनः मायामात्राणि विज्ञाय तद्द्रष्टारं परं स्मरेत् येन प्रसुप्तः पुरुषः स्वापं वेदात्मनस्तदा सुखं च निर्गुणं ब्रह्म तमात्मानमवेहि माम् उभयं स्मरतः पुंसः प्रस्वापप्रतिबोधयोः अन्वेति व्यतिरिच्येत तज्ज्ञानं ब्रह्म तत्परं यदेतद्विस्मृतं पुंसो मद्भावं भिन्नमात्मनः ततः संसार एतस्य देहाद्देहो मृतेर्मृतिः लब्ध्वेह मानुषीं योनिं ज्ञानविज्ञानसम्भवाम् आत्मानं यो न बुध्येत न क्वचिच्छममाप्नुयात् स्मृत्वेहायां परिक्लेशं ततः फलविपर्ययम् अभयं चाप्यनीहायां सङ्कल्पाद्विरमेत् कविः सुखाय दुःखमोक्षाय कुर्वाते दम्पती क्रियाः ततो निवृत्तिरप्राप्तिर्दुःखस्य च सुखस्य च एवं विपर्ययं बुद्ध्वा नृणां विघ्नाभिमानिनाम् आत्मनश्च गतिं सूक्ष्मां स्थानत्रयविलक्षणां दृष्टश्रुताभिर्मात्राभिर्निर्मुक्तः स्वेन तेजसा ज्ञानविज्ञानसन्तुष्टो मद्भक्तः पुरुषो भवेत् एतावानेव मनुजैर्योगनैपुणबुद्धिभिः स्वार्थः सर्वात्मनाग्नेयो यत्परात्मैकदर्शनं त्वमेतच्छ्रद्धया राजन् अप्रमत्तो वचो मम ज्ञानविज्ञानसम्पन्नो धारयन्नाशु सिद्ध्यसि
श्रीशुक उवाच आश्वास्य भगवानित्थं चित्रकेतुं जगद्गुरुः पश्यतस्तस्य विश्वात्मा ततश्चान्तर्दधे हरिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुः परमात्मदर्शनं नाम षोडशोऽध्यायः।